नमः। ओम श्री गणेशाय नमः। सरस्वत्यै नमः। गुरुभ्यो नमः। कुलदेवताय नमः। सीतारामचन्द्राभ्यां नमः। उमामहेश्वराभ्यां नमः। लक्ष्मीनारायणाभ्यां नमः। मातृभ्यो पितृभ्यो नमः। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। वनस्पतिरसैर्दिव्यैः नानागन्धैः सुसंयुतम् आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। सद्गुरुपरब्रह्मणे नमः। धूपमाघ्रापयामि। ज्ञानज्योतिस्वरूपस्त्वम् आत्मज्ञानप्रदायक। घृतवर्या कृतं दीपं दर्शयामि स्वीकुरु प्रभो। सद्गुरुपरब्रह्मणे नमः। दीपं दर्शयामि। चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुः। सत्यं तत्क्षं परिचिन्तयामि। अमृतमस्तु अमृतोपस्तरणमसि स्वाहा। सद्गुरुपरब्रह्मणे नमः। नैवेद्यं समर्पयामि। पूगीफलैः सकर्पूरैः नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां। सद्गुरुपरब्रह्मणे नमः। ताम्बूलं समर्पयामि। नीराजनमिदं ज्ञानदीपका सद्गुणाकर। पूरयित्वा मनोवाञ्छां स्वीकुरु भजनप्रिय। मङ्गलं ज्ञानसम्पन्ना मङ्गलं सुजनप्रिय। मङ्गलं जगदुद्धारा मङ्गलं देशिकोत्तम। श्रद्धाभक्त्या अक्षतैश्च हृत्पद्मसहितं गुरु। मयार्पितं मन्त्रपुष्पं स्वीकुरु शिष्यवत्सल। नमः प्रसन्नवदना नमः कारुण्यसागर। नमः कर्मफलत्यागिन् नमः पापनिकुन्तन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। सद्गुरुपरब्रह्मणे नमः। आत्मसमर्पणं समर्पयामि। सद्गुरुपरब्रह्मणे नमः। छत्रमाश्चादयामि। सद्गुरुपरब्रह्मणे नमः। चामरं वीचयामि। सद्गुरुपरब्रह्मणे नमः। नृत्यं दर्शयामि। सद्गुरुपरब्रह्मणे नमः। आन्दोलिकानारोहयामि। सद्गुरुपरब्रह्मणे नमः। स्वानारोहयामि। सद्गुरुपरब्रह्मणे नमः। गजानारोहयामि। सद्गुरुपरब्रह्मणे नमः। समस्तराजोपचार देवोपचार शित्युपचार भक्त्युपचार पूजां समर्पयामि। सर्वं श्री साईनाथार्पणमस्तु। शुभं भवतु। श्री साईनाथ महाराज की जय। भरद्वाज महाराज की जय। మిత్రులారా, మరొకసారి బాబా చరణాలకు శిరస్సు ఉంచి నమస్కరిస్తూ మనల్ని అందరినీ అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాను. వారు మన ప్రార్థన ఆలకిస్తారు, మనం అనుగ్రహిస్తారు. మిత్రులారా, ఈరోజు 2025వ సంవత్సరం మార్చి నెల 25వ తేదీ సాయంత్రం
బాబా హారతి అనంతరం నేను చేసినటువంటి పూజ శ్రీ గురు చరణం శరణం శరణం